ஸ்ரீமத் பாகவதம் 6வது ஸ்கந்தம் 16வது அத்தியாயம். அத ஷோடசோऽध्यायः. ஸ்ரீசுக உவாச்ச. அத தேவருஷிராஜன் சம்பரேதம் நிருபாத்மஜம் தர்ஷயித்வேதி ஹோவாச்ச ஞாதீனாமனுஷோச்சதாம். நாரத உவாச்ச. जीवात्मन् पश्य भद्रं ते मातरं पितरं च ते सुहृदो बान्धवास्तप्ता शूचात्वत्कृतया भृशम्. कलेवरं स्वमाविश्य शेषमायुः भुङ्क्ष्व भोगान् पितृ प्रातान् अधितिष्ठ नृपासनम्. जीव उवाच. कस्मिन् जन्मन्यमि मह्यं पितरो मातरो भवन् कर्मभिर्भ्राम्यमाणस्य देवतेर्यङ्घ्रियोनिषु बन्धुं ज्ञात्यरिमध्यस्थ मित्रोदासीन विद्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मितः. यथा वस्तूनि पन्यानि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो ह्यनित्यो दृश्यते नृषु यावद्यस्य हि सम्बन्धो ममत्वं तावदेव हि. एवं योनिगतो जीव स नित्यो निरहङ्कृतः यावत्यत्रोपलभ्येत तावत् स्वत्वं हि तस्य तत्. एष नित्यो व्ययसूक्ष्म एष सर्वाश्रयस्वदृक् आत्ममाया गुणे विश्वम् आत्मानं सृजति प्रभुः. न ह्यस्याति प्रिय कश्चिन्नाप्रियस्व परोऽपि वा एक सर्वधियां द्रष्टा कर्तॄणां गुणदोषयोः. न दत्त आत्मा हि गुणं न दोषं न क्रियाफलम् उदासीनवदासीन परावरुदृगीश्वरः. श्रीशुक उवाच. इत्युदीर्य गतो जीवो ज्ञातयस्तस्य ते तदा विस्मिता मुमुचुः शोकं चित्वा आत्मस्नेहशृङ्खलाम्. निःकृत्य ज्ञातयो ज्ञातेर्देहं कृत्वोचिताक्रियाः तत्यजुदुस्त्यजं स्नेहं शोकमोहभयार्तिदम्. बालज्ञो व्रीडितास्तत्र बालहत्या हतप्रभाः बालहत्याव्रतं चेरुर्ब्राह्मणर्यन्निरूपितम् यमुनायां महाराज स्मरन्त्यो द्विजभाषितम्. स इत्थं प्रतिबुद्धात्मा चित्रकेतुद्विजोक्तिभिः गृहान्तगूपान् निष्क्रान्त सरपङ्खादिवद्विपः कालिन्द्यां विधिवत् स्नात्वा कृतपुण्यजलक्रियः मौनेन संयत प्राणो ब्रह्मपुत्राववन्दत. अथ तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवान् नारद प्रीतो विद्यामेधामुवाचः. ॐ नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय अनिरुद्धाय नमः संकर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मा रामाय शान्ताय निवृत्तवैददृष्टये आत्मानन्दानुभूत्यैव न्यस्ता शक्त्युर्मये नमः हृषिकेशाय महते नमस्ते विश्वमूर्तये. वचस्य परते प्राप्य एको मनसा सह अनामरूपश्चिन्मात्र सोऽव्यानः सदसत्परः यस्मिन्निदं यदश्चेदं तिष्ठदभ्येति जायते
मृण्मयेष्विवं मृज्जातिस्तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनोबुद्धीन्द्रियासवः अन्तर्बहिः च विततं व्योमवत्तन्नदोऽस्म्यहम्। देहेन्द्रियप्राणमनोधियो मे यदं च विद्धा प्रचरन्ति कर्मसु नैवान्यदा लोकमिवाप्रतप्तं स्थानेषु तद्द्रष्टृपदेशमेति। ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सकलसात्वतपरिवृढ निकरकर कमलकुट्मलोपलालितचरणारविन्दयुगल परम परमेष्टिं नमस्ते। श्रीशुक उवाच भक्तायै तां प्रपन्नाय विद्यामादिश्य नारदः इय अङ्गिरसा साकं धाम स्वायम्भुवं प्रभो। चित्रकेतुस्तु विद्यां तां यथा नारदभाषितां धारयामास सप्ताहम् अभक्षेषु स माहितः। ततश्च सप्तरात्रान्ते विद्यया धार्यमाणया विद्याधारधिपत्यं स लेभे प्रतिहतं नृपः। ततः कतिपयाहोभिर्विद्ययेद्धमनोगतिः जगामदेवदेवस्य शेषस्य चरणान्तिकम्। मृणालगौरं क्षितिवाससंस्फुरत् किरीटकेयूरकटित्रकङ्कणं प्रसन्नवक्त्रारुणालोचनं वृतं ददर्श सिद्धेश्वरमण्डलैप्रभुम्। तद्दर्शनद्वस्तसमस्तकिल्बिषः स्वच्छामलान्तःकरणोऽभ्ययान्मुनिः प्रवृद्धभक्त्या प्रणयाश्रुलोचनः प्रहृष्ट रोमान् अमदादिपूरुषम्। स उत्तमश्लोकपदाब्जविष्टरं प्रेमाश्रुलेशैरूपमेघयन्मुहुः। प्रेमोपरुद्धा किल वर्णनिर्गमो नैवाशकत्तं प्रसमेदितुं चिरम्। ततः समाधाय मनोमनीषया बभाषयेतत्प्रतिलब्धवागसौ नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतशास्त्रविग्रहम्। चित्रकेतुरुवाच अजितजितः समम् अधिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्तेऽपि च भजताम कामात्मनां य आत्मधोतिकर्णः। तव विभवः खलु भगवन् जगदुत्तयस्थितिलाय दीनि विश्वसृजस्तेऽंसां शास्तत्र मृषा स्पर्धन्ते पृथग्भिन्नमध्या। परमाणुपरमहतोस्त्वात्मात्यन्तात्तरवर्तित्रयविदूरः आधवन्तेऽपि च सत्त्वानां यद्ध्रुवं तथैवान्तरालेऽपि। क्षित्यादिभिरेष किलावृतः सप्तभिर्दश गुणोत्तरैराण्डकोशः यत्र पतत्यनुकल्पसहाण्डकोटिकोटिभिस्तदनन्दः। विषयतृषो नरपशवो य उपासते विभूतिर्न परं त्वाम्। तेषामाशिष ईश तदनो विनश्यन्ति यथा राजकुलम्। कामधियस्त्वयि रचिता न परमरोहन्ति यथा करम्भबीजानि। ज्ञानात्मन्यगुणमये गुणगणतोऽस्य द्वन्द्वजालानि। जितमजित तथा भवता यथाह भागवतं धर्मम् अनवद्यम्। निष्किञ्चना ये मुनय आत्मारामयमुपासते अपवर्गायः। विषममतिर्न यत्र नृणां त्वमहमिति मम तवेदि च यदन्यत्र। विषमधिया रचितो यसह्य विशुद्ध क्षयिष्णुरधर्म बहुलः।
कक्षेमो निजपरयो कियानर्थ स्वपरद्रुहा धर्मेण स्वद्रोहा तव कोप परसंबीडया च तथा धर्मः न व्यभिचरति तवेक्षायया ह्यभिहितो भागवतो धर्मः स्थिरचरसत्त्वकदम्बेषु अवपृथग्धियो यमुपासते द्वार्याः न हि भगवन्न घटितमिदं त्वद्दर्शनान् नृणाम् अखिलपापक्षयः यन्नाम सकृच्छ्रवणात् पुल्कसखोऽपि विमुच्यते संसारात् अथ भगवन् वयमधुना त्वदवलोकपरिमृष्टाशयमलाः सुरऋषिणा यदुदितं तावकेन कथमन्यथा भवति विदितमनन्तसमस्तं तव जगदात्मनो जनैरिहाचरितम् विज्ञाप्यं परमगुरो क्यदिव सवितुरिव कथ्योतैः नमस्तुभ्यं भगवते सकलजगत्स्थितिलयोदयेशाय दुरवसितात्मगतये कुयोगिनां विधा परमहंसाय यं वै स्वशन्तमणुविश्वसृजस्वशन्ति यं चेकितानमतु चित्तय उचकन्ति भूमण्डलं सर्षपायति यस्य मूर्ध्नि तस्मै नमो भगवतेस्तु सहस्रमूर्ध्ने। श्रीशुक उवाच संस्तुतो भगवान् एवम् अनन्तस्तमभाषत विद्याधरपतिं प्रीतः चित्रकेतुं कुरुद्वः। श्रीभगवान् उवाच यन्नारदाङ्गिरोभ्यां ते व्याहृतं मेनुशासनं संसिद्धोऽसि तया राजन् विद्यया दर्शनाच्च मे अहं वै सर्वभूतानि भूतात्मा भूतभावनः शब्दब्रह्म परं ब्रह्म ममोभशाश्वती तनो लोके विततमात्मानं लोकं चात्मनि सन्ततम् उभयं च मया व्याप्तं मयि चैवोभयं कृतम् यथा सुषुप्तपुरुषो विश्वं पश्यति चात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्नवुत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञाय तद्द्रष्टारं परं स्मरेत् येन प्रसुप्तपुरुषः स्वापं वेदात्मनस्तथा सुखं च निर्गुणं ब्रह्म तमात्मानमवेहि माम् उभयं स्मरतः पुंसः प्रस्वापप्रतिबोधयोः अन्वेति व्यतिरिच्येत तज्ज्ञानं ब्रह्म तत्परम् यदेतद् विस्मृतं पुंसो मद्भावं भिन्नमात्मनः ततः संसार एतस्य देहाद्देहो मृते मृतिः लद्वेहमानुषीं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न बुध्येत न क्वचित् क्षमम् अप्नुयात् स्मृत्वेहायां परिक्लेशं ततः फलविपर्ययम् अभयं चाप्यनिहायं सङ्कल्पाद्विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वाते दम्पतिक्रियाः ततो अनिवृद्धिरप्राप्तिर्दुःखस्य च सुखस्य च ये पुं विपर्ययं बुद्ध्वा नृणां विज्ञाभिमानिनाम् आत्मनश्च गतिं सूक्ष्मां स्थानत्रयविलक्षणाम् दृष्टश्रुताभिर्मात्राभिर्निर्मुक्तस्वेन तेजसा ज्ञानविज्ञानसन्तुष्टो मद्भक्तः पुरुषो भवेत् एतावानेव मनुजैर्योगनैपुणबुद्धिभिः स्वार्थसर्वात्मना ज्ञेयो यत्परात्मैकदर्शनम्
त्वमेतच्छ्रद्धया राजन्न प्रमत्तो वचो मम ज्ञानविज्ञानसम्पन्नो धारयन्नाशु सिद्ध्यसि। श्रीशुक उवाच आश्वास्य भगवान् मित्तं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततः शान्तदधे हरिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतो परमात्मदर्शनं नाम षोडशोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।